अपरितोषाद् विदुषां न साधु मन्ये प्रयोग विज्ञानम् बलवदपि शिक्षितानाम् आत्मन्य प्रत्ययं चेतः। सुरभारत्यां सुगुम्फितां प्रयोगरूपां सर्वतः सुसंस्कृतां वार्तावली संहितामादाय अभिवादन पुरस्सरम् उपस्थितः अहमत्र गवीषद्विवेदी। शिक्षितानां विदुषां सुहृदाञ्च स्वागताय अत्र अहं सत्यप्रिया अपि अभिवादनाञ्जलिं प्रस्तौमि। सत्यप्रिये, नूतनः अंकः एषः महता यत्नेन सिद्धः खलु, परं दर्शकानां हृत्सु आनन्दं किं वा ज्ञानं जनयिष्यति एषः? व्यर्थम् एव चिन्तयति भवान्। प्रयत्नः तु कृतः खलु वार्तावलीगणेन। अस्माकं विवेकिनः दर्शकाः अवश्यम् औत्सुक्येन पश्यन्तः सन्ति, उत्सुकाः च सन्ति अद्यतनं नवं सुभाषितं श्रोतुम्। नूनमेव गुणदोषख्यापकं वादिनः शक्ति संसूचकं च अद्यतनं सुभाषितम् अत्र अस्ति भवतां समक्षम्। दोषानपि गुणीकर्तुं दोषीकर्तुं गुणानपि शक्तो वादी न तत्तथ्यं। दोषा दोषा गुणा गुणा। वाद विवाद में कुशल व्यक्ति दोषों को भी गुण और गुणों को भी दोष सिद्ध करने में समर्थ हो सकता है, किंतु वह सत्य नहीं होता। दोष दोष ही है और गुण गुण ही है। A person skilled in debate may be able to prove false as virtues and virtues as false, but that is not the truth. There are false, false, and virtues, virtues. ज्ञानवर्धकं लोकोपयोगी च अस्ति एतत् सुभाषितम्। तस्मातेव एतस्य सुभाषितम् इति संज्ञा खलु। परं लोके तु सर्वविधम् आचरणं दृश्यते, तस्मात् गुणाः कदाचित् दोषत्वेन प्रदर्श्यन्ते, दोषाः च गुणत्वेन। तदपि सत्यं गवीश। परं वयं तु अशेषेण विमृश्य एव दूरदर्शन समाचारवाहिन्या देशविदेशेभ्यः संकलिताः विविधघटनाः अत्र उपस्थापयामः। केवलं वृत्तं पूर्णं वृत्तम् इति उद्देश्यं लक्ष्यीकृत्य कथा प्रवाहे तर्हि प्रस्तुमः प्रवाहि वार्ताः। वाराणसीतः डिब्रूगढ़पर्यन्तं विश्वस्य दीर्घतमं नदीयानं प्रधानमन्त्रिणा सध्वजं समारब्धम्। प्रधानमन्त्रिणा काश्यां पटमण्डपपरं नगरं समेत्य 1,000 कोटि रूप्यकाणाम् आन्तरिक जलमार्ग परियोजनानाम् उद्घाटनं शिलान्यासादिकमपि कृतम्। प्रधानमन्त्री नरेन्द्र मोदी कर्णाटकस्य हुबली नगरे जनवरी मासस्य 12 दिनाङ्कतः आरब्धं राष्ट्रिय युव महोत्सवम् उद्घाटितवान्। प्रधानमन्त्रिणा उक्तं यत् उत्तिष्ठत जाग्रत लक्ष्यप्राप्तेः पूर्वं न विरमत इति। विवेकानन्दवर्योक्तिः भारतस्य युवजनेभ्यः जीवनमन्त्रस्वरूपा इति। 17 प्रवासी भारतीय दिवस सम्मेलनम् इन्दौरनगरे सम्पन्नम्। राष्ट्रपतिः विविध क्षेत्रेषु उत्कृष्ट कार्य सम्पादकानां 27 प्रवासी भारतीयानां सम्मानं कृत्वा अस्माकं परम्परा वसुधैव कुटुम्बकम् इति निरूपितवान्। राज्य प्रशासनेन सह केन्द्र प्रशासनमपि उत्तराखण्डस्थस्य जोशीमठस्य भूस्खलन स्थितिं प्रति विशेषतः समीक्षते। जोशीमठनगरे कस्याश्चिदपि अप्रिय घटनायाः निवारणाय राज्य केन्द्रापत् प्रतीकारबलयोः दलानि नियोजितानि सन्ति। सम्प्रति प्रायः 69,100 संख्याकानां कुटुम्बानां शतशः जनाः स्थानान्तरिताः सन्ति। दिल्ल्याः रक्तदुर्गे बहुप्रतीक्षितस्य प्रकाशध्वनि प्रदर्शनस्य उद्घाटनं केन्द्रीय गृहमन्त्री अमित शाहः कृतवान्। जय हिन्द इति शीर्षकेण एतस्य नूतनावतारस्य प्रकाशस्य ध्वनि प्रदर्शनस्य च 17 शताब्द्याः आरभ्य वर्तमानकालपर्यन्तं भारतस्य इतिहासस्य शौर्यस्य च नाटकीयं प्रदर्शनं कृतमस्ति। पूर्व केन्द्रीय मन्त्री अथ जदयू इत्येतस्य दलस्य वरिष्ठनेतुः शरद यादवस्य दिल्ल्यां निधनम् अभूत्। सः 75 वर्षीयः आसीत्। शरद यादवः पूर्व प्रधानमन्त्रिणः अटल बिहारी वाजपेयी वर्यस्य नेतृत्वपरे प्रशासने मन्त्रिरूपेण अपि कार्यं कृतवान्। महार्घतायाः विषये प्रशासनपक्षतः जनसामान्यार्थं तुष्टिः अवाप्ता अस्ति। विगतैकवर्षे क्षुद्रक महार्घतामितिः प्रतिशतं 5.72 यावत् न्यूनीकृता अस्ति। पूर्वं नवम्बर मासे मितिः एषा प्रतिशतं 5.88 इति आसीत्। वस्तुतः सम्प्रति समग्रम् एव विश्वं महार्घता पीडितम् अस्ति।
अफगानिस्तानस्य राजधान्यां काबुल नगरे विस्फोटने प्रायः 20 जनाः मृताः, बहवः जनाः च व्रणिताः जाताः। एषा घटना विदेशमन्त्रालयस्य बहिः अभवत्। भारतीयः ज्ञानराशिः अद्भुतः। ऋषिभिः कृता कालगणना तस्य प्रमाणभूता अस्ति। कियत् उन्नतम् आसीत् खगोलशास्त्रीयम् अध्ययनम् अस्मत् पूर्वजानाम्। आम्, तादृशम् अध्ययनं पुनः भवतु। तदर्थं भारतीय ज्ञान परंपरा नाम्ना भारतीय विद्यानां पुनरुज्जीवनाय यत्नः प्रवर्तते। प्रविधि संस्थानेषु अपि एषः प्रयासः दृश्यते अधुना। तादृशम् एव निदर्शनं प्रस्तुतम् अस्ति खड़गपुरस्थितेन भारतीय प्रौद्योगिकी संस्थानेन, येन भारतीय कालगणना धारिता दिनदर्शिका प्रकाशिता अस्ति। दर्शकाः आयान्तु अवलोकयामः एतस्मिन् प्रसंगे विशिष्टं वृत्तम्। गौरवशालिन्याः भारतीय ज्ञान परंपरायाः उत्कर्षः सर्वविदितः एव, परञ्च पाश्चात्य प्रशासकैः, वैज्ञानिकैः, दार्शनिकैश्च सम्भूय भारत महिम्नः कृतः अनारतम् अपकर्षः। What is happening today, the old order science, the reductionist science, the Newtonian, Darwinian, the Marxist and the Freudian science is taking a backseat. Instead, there is a postmodern science, the non-linear science, the quantum science, the nanoscience, the green and the inclusive science, which is slowly recognizing the age-old wisdom of Indian knowledge system. अनेन हि कारणेन वैश्विकैः अनेकैः दर्शन विज्ञानाध्यात्म भावयुतैः प्रकृष्ट पुरुषैः तेषां खण्डनं विहाय सततं भारतीया ज्ञान विज्ञान प्रज्ञान प्रणाली विश्वमंचे मंडिता। So this is the whole foundation of Indian knowledge systems, which is a complete foundation which says Urdhva Moolam, the roots above and the branches below, where the entire knowledge systems evolves from the material to the moral, ethical, cultural and the spiritual. So in Indian knowledge systems, all the levels, all the branches finally go back to the roots. निष्कर्ष रूपेण अस्याहि प्रमाणं त्रयोविंशत्युत्तर 2000 वर्षस्य एकस्मिन् कालान्धरे दरी दृश्यते। Calendar begins in the month of January with a discussion that happened in 1893 between Swami Vivekananda, electrician Nicholas Tesla, great physicist Hermann Helmholtz and great electrician Lord Kelvin, who was one of the proto-fathers of quantum physics. And they discussed about the relationship between the two denominators of prana and akasha and force and matter in modern science, which is the beginning of Indian knowledge systems. This is the month of May when Elia Prajojain in the 70s got his Nobel Prize, and he published a Nobel Prize winning book which has the picture of Natarajan as a symbol of quantum physics and cosmological balance and cosmology itself. And finally, it was published in another bestseller, which is the Tao of Physics. And the year 2004, Nataraj was accepted by the top scientist in CERN in Switzerland. Last year, in 2022, the Nobel Prize in Physics, which is by Alan Aspect and his team, points out the whole foundation of the integrated, interconnected bed of consciousness that pervades the whole cosmos and also the consciousness within, which is the Akhanda Mandalakaram Vyaptangena Characharam, and the famous quotations from the Isha Upanishad and the Gita, which says Sarvabhutas Tatmanam and Sarvabhutani Chatmani. Everything is built within that one, and that one is also embedded in everything, and the two together forms the integrity in the whole universe. So it shows that Indian knowledge system today has entered the world stage, and you can see the top scientists and about 10 Nobel laureates talking about Indian knowledge systems again and again. विश्वगुरुः भारतवर्षम् इति शीर्षकयुतः अयं कालन्धरः अस्मिन् सम्पूर्णे अपि वर्षे जनजनेषु
विश्वचेतनायै भौतिकप्रगत्यै आध्यात्मिकोन्नत्यै च भारतीयमनीषिणाम् अनुसन्धानं प्रख्यापयिष्यति इति निश्चप्रचम्। वार्तावल्यै सुनीलः जोशी, डीडी न्यूज़। जीवतात् भारतीया ज्ञानपरम्परा सदा उपास्याः च एतस्याः ज्ञानपरम्परायाः संरक्षकाः प्रसारकाः च आचार्याः। अधुना एतादृशानाम् आचार्याणामेव संवादं श्रोतुं कल्पितं त्रिज्या प्रभागं यावत् सम्प्राप्ताः वयम्। सत्यप्रिये, कः विद्वान् अस्ति अद्य संवादातिथिः? यः खलु वैदिकशिक्षायै प्रथितयशाः विविधशास्त्रेषु नदीष्णः गुरुकुलपद्धत्याः संरक्षकः अथ च गुरुकुलकाङ्गडी विश्वविद्यालयस्य कौलपत्यं निर्वहति। ज्ञातम्। आयान्तु दर्शकाः, कुलपतिना आचार्येण सोमदेव शतांशुवर्येण सह साधितं संवादम् आस्वादयामः। आचार्याः प्रणामाञ्जलिं पुरस्सरम् अद्य अस्माकं कार्यक्रमे अहं प्रज्ञा भवतां हार्दं स्वागतं व्याहरामि। धन्यवादः। अहमपि सर्वान् प्रणमामि। आचार्याः, भवताम् अशेषम् अध्ययनं गुरुकुलीयम् अस्ति। वर्तमानकाले विद्यालयीय शिक्षायां गुरुकुलशिक्षा प्रणाल्याः कः उपयोगविशेषो वर्तते? अस्मिन् विषये किं चिन्तयन्ति भवन्तः? मम सौभाग्यम् एतत् कि मया गुरुकुले सर्वांगीणम् अध्ययनं प्राप्तं। विशेषतः गुरुकुल प्रभाताश्रमे, यः इदानीं विश्वस्य न केवलं भारतस्य अग्रिमं संस्थानं विद्यते, तत्र मया अध्ययनस्य सौभाग्यं प्राप्तं। गुरुकुलीय शिक्षा इत्युक्ते अहं यत् मम मनसि वर्तते, गुरोः सान्निध्ये स्थित्वा या शिक्षा अवाप्यते सा एव गुरुकुलशिक्षा। गुरुकुलशिक्षा इत्युक्ते न केवलं व्याकरणस्य संस्कृतस्य वा अध्ययनं, गुरुकुलशिक्षा पद्धतिर्वर्तते, यया पद्धत्या तत्र गुरुकुलनिवास मात्रेण कश्चिदपि छात्रः सर्वांगिणीं विद्यां प्राप्तुम् अर्हति। यथा कश्चित् लोहकारस्य पुत्रः कुत्रापि लोहविद्यां शिक्षितुं न गच्छति, अपि तु तत्र परिवारे स्थित्वा एव सर्वां लोहकारस्य लोहविद्यां सः अधिगच्छति। तथैव यः गुरुकुले निवासं करोति, गुरुकुले अधीते वा, तत्र अध्ययन निवास मात्रेण गुरोः सान्निध्य मात्रेण सर्वाः विद्या सा अधिगन्तुं शक्नोति। अस्य यत् स्वरूपं वर्तते, अस्माकं ब्रह्मचर्यसूक्ते सविशदं प्रतिपादितं वर्तते। आचार्यः उपनयमानो कृणुते गर्भमन्तः इत्युक्ते अनेन मन्त्रेणेव गुरुकुलशिक्षायाः यद् वैशिष्ट्यं वर्तते, तत् यथा काचित् माता स्वशिशुम् उदरे बिभर्ति, तत्र च तस्य पालनं, पोषणं, संरक्षणं, संस्कारप्रदानं माता करोति, तथैव गुरोः कुले निवासमात्रेणैव तत्रत्या या पद्धतिः वर्तते, तस्य छात्रस्य सर्वांगीणं विकासम्, आध्यात्मिकम्, आदिदैविकम्, आदिभौतिकं सर्वविधाम् उन्नतिं चिन्तयति, साधयति। अद्यतनीयकाले विद्यालयेषु या शिक्षा प्रचलति, तस्य एकमेव उद्देश्यं विद्यते, कथञ्चित् अर्थोपार्जनं भवेत्। अर्थं जीवनस्य साधनं विद्यते, न तु सर्व अर्थं जीवनस्य समग्रम् उद्देश्यं वा अन्तिमं लक्ष्यं कथयितुं शक्यते। अतः जीवनं सुखमयं कर्तुं या अस्माकं वैदिकी गुरुकुल शिक्षा पद्धति वर्तते, सा सार्वकालिकी वर्तते, सार्वभौमिकी वर्तते। तस्य सर्वेषु देशेषु सर्वेषु कालेषु नितराम् आवश्यकता विद्यते एवं अहम् अनुभवामि। वैदिक अनुसन्धानस्य सामयिके काले का प्रासंगिकता अस्ति? के लाभाः, का च संभावना इति कृपया विशदयन्तु। यथा वयं विद्मः, वेदज्ञानं सार्वभौमं शाश्वतिकं विद्यते। केवलं भूतकाले भविष्यत्काले वा वेदज्ञानस्य आवश्यकता भविष्यति भविता वा, एतत् सर्वथा त्याज्यं। वैदिकज्ञानं यथा सार्वकालिकं वर्तते, तो अधुनापि वेदज्ञानस्य वैदिक विषय अनुसन्धानस्य त एव लाभाः विद्यन्ते, या पुराकाले आसन् वा भविष्यत्काले भविष्यन्ति।
यापि जीवनसम्बन्धिनः विद्याः सन्ति तेषां वेदे विद्यमानता विद्यते। एतद् विक्षेपमनुना उक्तं सर्वज्ञानमयो हि स। अधुना अहं विगतदिवसेषु पठन् आसम्, यदा अस्माकं नासा संस्थानेन मंगलग्रह प्रति अंतरिक्षयानं प्रेषितं, तत्र तस्य योजनातः पूर्वं ते आगत्य वाराणस्यां ये सूर्यसिद्धान्तस्य वा आर्यभट्ट्यादि ग्रन्थानां ये विशेषज्ञातारः आसन्, तेषां सविधे स्थित्वा तेषां ग्रन्थानां सर्वाङ्गीणम् अध्ययनं कृत्वा भौमग्रह मंगलग्रह वा कदा कुत्र वर्तते, कथं तत्र यानं प्रेषयिष्यते, एतत् सर्वं चिन्तयित्वा तेषां योजना प्रारब्धा। एतत्तु सामान्य उदाहरणमात्रं विद्यते। वेदसम्बन्धिन्यः याः विद्या वर्तन्ते ते ताः विद्या नूनं सर्वदा सर्वमानवेभ्यः सर्वजनेभ्यः हितकारिण्यः सन्ति। अतः वेदानुसन्धान क्षेत्रे यावदपि कार्यं क्रियते करिष्यते वा तत्सर्वम् अल्पमेव भविष्यति। अन्यच्च एक उदाहरणम् अहं स्मरामि। तत्र सूर्यसिद्धान्ते एव भूभग यन्त्रस्य वर्णनं विद्यते। तत् एकं यथा कथञ्चित् हस्तादीना सञ्चालयित्वा तत् पुनः विना कामपि विना ऊर्जां तद् यानं सततं चालयितुं वयं शक्नुमः। एकदा प्रारब्धम् अस्माभिः कथञ्चित् पुनः तस्य सञ्चालनाय अन्य कस्यापि शक्तेः आवश्यकता न भवति। तो मन्ये अस्मिन्नपि वैज्ञानिककाले एतादृशस्य यन्त्रस्य केनापि आविष्कारः न कृतः इति अहं स्मरामि। तो एवं विधानि बहुविधानि विज्ञानानि अस्माकं ग्रन्थेषु विद्यन्ते। तेषां विवेचनं तेषु विषयेषु शोधकार्यं नितराम् आवश्यकं वर्तते, अहम् एवं चिन्तयामि। वैदिक विज्ञान विषये यथोक्तं भवद्भिः, आधुनिक विज्ञान परिदृश्ये वैदिक विज्ञानस्य किं स्थानम्? आधुनिक विज्ञानं सर्वथा अस्माकम् एकपक्षीयं विद्यते। वयं विकासं कुर्मः, परं तेन विकासेन मनुष्यजातिः कियत् सुखं शान्तिं वा अधिगच्छति एतत् चिन्त्यं विद्यते। एकं पुस्तकं विद्यते, बहु वर्षपूर्वं लिखितं, विज्ञान प्रगति संरक्षण या विनाश। महात्मा गांधी महोदयस्य कयाचित् शिष्यया एतत् पुस्तकं लिखितं विद्यते। तो सामान्य वस्तुतः आरभ्य परमाणु विज्ञान पर्यन्तं यद् विज्ञानं विद्यते तेषां के लाभः का क्षतयः एते सर्वे विषयाः तत्र विस्तरशः चर्चिताः सन्ति। यथा सामान्य वयं प्रतिदिनं क्लोरीन माध्यमेन क्लोरीन रासायनिकं जले मेलयित्वा अस्माकं नगरपालिका अधुनापि अस्माकं जलम् आपूर्तयति। परं क्लोरीन रासायनिकं शरीरस्य कृते कियत् हानिकारकं वर्तते एतद् वयं सर्वे सुतरां विद्मः। पुनरपि अधुनापि तत् प्रयुज्यते। तेन माध्यमेन अनेक प्रकारका रोगाः, कर्कटादि रोगाः जायन्ते। अपरत्र अस्माकं कृषिविज्ञानं वर्तते, पारसरादि कृषिशास्त्रं विद्यते। तत्र गोमय गोमूत्रादीनाम् उपयोगेन, प्राकृतिक उर्वरकाणाम् उपयोगेन कथम् अमृतयुक्ता कृषि सस्यादि उत्पादनं कर्तुं शक्यते एतत् तत्र सविस्तरं प्रतिपादितं विद्यते। संक्षेपेण वक्तुं शक्यते यद् अस्माकं वैदिकं विज्ञानं वर्तते तत् चिरकालिकं वर्तते, सर्वहितकारकं वर्तते, सर्वथा हानिरहितं विद्यते। अतः अस्मिन् क्षेत्रे वैदिक विज्ञानस्य महती आवश्यकता विद्यते। वैदिक शब्दानां संस्कृतवाङ्मयानां प्रत्येकः सर्वेपि शब्दाः ज्ञानविज्ञानमयाः विद्यन्ते। यथा अस्माकं याज्ञवल्क्यमुनिप्रणीत शतपथब्राह्मणे अनेक सहस्रवर्षपूर्वं हृदयम् इति अक्षरत्रयं ह्री हरति ददाति य याति। य शरीरात् सर्वं रक्तम् आहृत्य संशोधयति, ददाति य याति सर्वदा यद् गतिशीलं वर्तते तन्नाम हृदयम्। एवं सर्वेपि शब्दाः सन्ति, ते सर्वे ज्ञानविज्ञानमयाः सन्ति। तेषाम् अध्ययनं विवेचनं नूनं स्यात्। और यद् वैदिक विज्ञानं वर्तते तत् सर्वहितकरं, सहजं, सरलं च विद्यते। निश्चप्रचं सर्वज्ञानमयो हि सः। आचार्याः, गुरुकुल काङ्गडी विश्वविद्यालयस्य उन्नत्यै के प्रयासाः आवश्यकाः?
कुलपतित्वेन भवन्तः किं मन्वते? मम सौभाग्यम् एतत्। अहं विगत 32 वर्षेभ्यः अत्र अध्यापयामि। यथा वयं सर्वे विद्मः, अमरहुतात्मना स्वामी श्रद्धानन्देन तस्मिन् काले, माने इतः 21-शतवर्षपूर्वं 1919 अस्य गुरुकुलस्य स्थापना कृता आसीत्। गुरुकुलस्य स्थापना एक समग्र क्रान्तिरूपेण आसीत्। राजनीतिक क्रांति, सामाजिक क्रांति, आर्थिक क्रांति, सांस्कृतिक परिवर्तनस्य क्रांति। तदानीं समाजे याः अपि समस्याः सन्ति तासां समस्यानाम् उन्मूलनाय स्वामी श्रद्धानन्देन अस्य गुरुकुलस्य स्थापना कृता आसीत्। तस्य लक्ष्यं कथं पूर्तिं गच्छेत्, एतत् प्रथमं मम लक्ष्यं वर्तते। साक्षात्कारस्य अन्तिमे चरणे अस्माकं दर्शकेभ्यः भवन्तः कं सन्देशं श्रावयितुम् इच्छन्ति? संस्कृतं नाम सर्वज्ञानविज्ञानमयं वाङ्मयं विद्यते अस्य। संस्कृतस्य अध्ययनेन वयं विश्वकल्याणं कर्तुं शक्नुमः। अस्माभिः एषा दैवी संस्कृतभाषा उपासयितव्या। अन्यच्च एतां भाषाम् अनुसृत्य गुरुकुलीय शिक्षा पद्धतिं च अनुसृत्य अस्माकं सर्वेषां कर्तव्यं वर्तते। समग्र मानवजातेः कल्याणं कर्तुं सर्वैरपि संस्कृतज्ञैः सन्नद्धैर्भाव्यम्। एनं सन्देशम् अहं दातुम् इच्छामि। ज्ञानवर्धकेन साक्षात्कारेण अनेन अस्माकं संस्कृतानुरागिणः दर्शकाः नितराम् आह्लादम् अनुभूय प्रेरिताः भविष्यन्ति। पौनःपुन्येन धन्यवादाः। आम्, अनुग्रहीताः स्मः। धन्यवादाः। सरलाः स्पष्टाः सहृदयाः भवन्ते ज्ञानिनः इति पुनरेकवारं दृढं जातम्। भारतीय ज्ञान परंपरा सततं वर्धेत, अथ च वर्धेत अस्माकं संहिता प्रवाहः। समयाभावात् बहुधा पत्राणि न दर्श्यन्ते अस्माभिः। तदर्थं क्षमापूर्वकं पुनरपि समानोत्साहेन एव पत्रप्रेषणाय तत्र भवन्तः प्रार्थ्यन्ते। एतेन सह एव सनिवेदनं गीतानुवादप्रेषणाय स्मारयामः अस्मदीयं स्पर्धागीतम्, यच्च अस्ति एतद्। राम करे हो, राम करे ऐसा हो जाए, मेरी निंदिया तोहे मिल जाए, मैं जागूं तू सो जाए, मैं जागूं तू सो जाए हो। दर्शकाः जानन्ति एव भवन्तः एतस्य गीतस्य गेयतानुकूलः मौलिकानुवादः निर्दिष्टदिनाङ्कं यावत् अस्मभ्यं प्रेषणीयः। संहिताक्रमः एषः अन्तम् आगतः। अधुना विरामवेलायां सत्यां तत्र भवद्भ्यः मकरसङ्क्रान्तिपर्वणः शुभकामना पुरस्सरम् अनुमत्यै प्रार्थयामः। मेलिष्यामः च अग्रिमे अङ्के। भवतु तावत् मङ्गलम्। नमो नमः। लोहित्यतीरयु विरजना वयमरननैव भयम्, लोहित्यतीरयु युवजना वयमरननैव भयम्। मुक्ति मेध्ये महद्हव्यै, मुक्ति मेध्ये महद्हव्यै, स्फुलिङ्गै साग्निभै। पुरोहितो यदि सपादि भवति, पुरोहितो यदि सपादि भवति, त्रासेन मूर्छिता। वयं स्वरुधिरै भूय बलिदानै, वयं स्वरुधिरै भूय बलिदानै, समग्रगामिना समरजया, समग्रगामिना समरजया। लोहित्यतीरयु विरजना वयमरननैव भयम्, लोहित्यतीरयु युवजना वयं मरननैव भयम्।